तो सभी लोग अपना माइक बंद कर लेंगे और बीच बीच में सभी से प्रश्नोत्तरी भी की जाएगी, तो उस समय आप लोग अपना माइक खोलेंगे। और अभी तक 41 लोग थे, अभी 35 लोग बच गए हैं। चलिए आज की कक्षा को प्रारंभ करते हैं। सरस्वती नमस्तुभ्यं वरदे कामरूपिणीं विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। सर्वप्रथम अस्माकं महत्स्वरूपा यास्मान् शिक्षा मनोविज्ञान इत्यस्य विषयः सुलभतया सुदृढ़तया पाठयन्ति अध्यापयन्ति च यस्याः सान्निध्यं नित्यस्माकं प्राप्तमेव भवति, या नित्यप्रतिदिनम् अस्माकं या नित्यः प्रतिदिनम् अस्माकं भविष्यसिद्ध्यर्थम् अस्माकं प्रेरयन्ति च तादृशीः आदरणीयाः पूजनीयाः वन्दनीयाः डॉक्टर मीनाक्षी सिंह महोदयाः चरणयोः अहं बारं नमस्कारं करोमि। अद्य आरभ्य अस्माकं पीपीटी कार्ययोजनायाम् अस्माकं सौभाग्यम् अस्ति, यस्यां सभायां सर्वप्रथम अहं सर्वे छात्राध्यापकाः छात्राध्यापिकाश्च मम सहपाठिनः सर्वेषाम् अहं हार्दं स्वागतं करोमि। मम प्रस्तुतिः विषयः बाल्यावस्थायाः बालकः केन प्रकारेण भाषिक विकासः, सामाजिक विकासः, संवेगात्मक विकासः, नैतिक विकासः च भवन्ति, तेषां विषये अस्माकम् अद्य वयं चर्चाः कुर्मः। वयं जानीमः बाल्यावस्थाः शिक्षा मनोविज्ञान बहुना वैज्ञानिकाः अस्ति। भिन्न भिन्न मतेः ते बाल्यावस्थायाः विवरणं कुर्वन्ति। मुख्यरूपेण 2 वर्षतः 12 वर्षपर्यन्तं बाल्यावस्थाः चलति। ये बाल्यावस्थाः 2 भागे विभक्ता अस्ति, पूर्व बाल्यावस्था, उत्तर बाल्यावस्था। तो प्रस्तुतिः प्रकरणं पूर्वम् अहं केचन प्रश्नाः पृच्छन्ति, ये जानन्ति ते हस्तम् उत्थाय वक्तुं शक्यते। बाल्यावस्थायाः ये लघुबालकाः भवन्ति तस्याः भाषिक विकासः केन प्रकारेण भवन्ति। ये तु लघुबालकाः सन्ति, 2 वर्षतः 12 वर्षपर्यन्तं बाल्यावस्था चलति। तत्र बाल्यावस्थाः भाषिक विकासः केन प्रकारेण
भवति तस्य विषये आयुष महोदय। वंदे गुरोर्मंडलम। नमो नमः महोदय। यह द्विवर्षतः अवस्थायां ये बालकाः तस्य भाषिक विकासः कर्णपूरैः सञ्जातः। तर्हि द्विवर्षतः बालकः पूर्णरूपेण स्फुटोच्चारणं वक्तुं न शक्यते। या नियत अवस्था संजाता खलु तर्हि एव सः वक्तुं शक्यते। तो यस्य भाषायां सः शृण्वन्ति, मम आशयः इदं वर्तते, श्रवणद्वारा तस्य भाषिक विकासः वर्तते। अस्तु, शोभनं शोभनम्। अन्येपि? अन्येपि कोऽपि वक्तुम् इच्छति? आम्, परवीन महोदय। परवीन महोदय, हरि ओम्। ध्वनिम् आयाति? ध्वनिं न आयाति सम्यक्तया। राज मिश्रा। हरि ओम्। राज मिश्रा महोदय अपि वक्तुम् इच्छति? नमो नमः महोदय। मम मते तु अनुकरणेन, यथा अनुकरणेन यः कोऽपि बालकः भवति तस्य भवति। अस्तु, अन्येपि कोऽपि बाल्यावस्थायाः लघुबालकस्य भाषिक विकासः कथं भवति? भास्कर महोदय। महोदय, बालकस्य शब्दं प्रयुज्य वाक्यरचना अपि आरभ्यते। यथा बालकः अम्मा, पिता, जलं, भोजनं, तस्य सरल शब्दान् बालकस्य द्विवर्षीय भाषा विकासे अभवत्। अस्तु, अग्रे चलामः। अधुना अहं मम पीपीटी उद्घाटयामि। तस्य दृष्ट्वा वयं किमपि देखिए। देखें, दिख रहा है सभी को? जी हाँ, दिख रहा है। अच्छा, दिख रहा है। तो वयं जानीमः बाल्यावस्थायाः 2 वर्षतः 12 वर्षपर्यन्तं चलति। तस्याः अवस्थायां किं किं भवति, केन केन प्रकारेण बालकस्य विकासः भवन्ति, तेषु सर्वेषु वयम् अत्र पठामः।
प्रस्तावनायां मध्ये बाल्यावस्था मानवीयजीवनस्य अतीव महत्वपूर्णा अवस्थाः सन्ति, वयं सर्वे जानीमः। अस्य अवस्थायां बालकस्य शारीरिकं, भाषिकं, मानसिकं, सामाजिकं, संवेगात्मक, नैतिकं च विकासः शीघ्रं भवति। पूर्वे चर्चा कृता वयं। बालकः अस्मिन् काले परिवेशस्य विभिन्नानां घटकानां प्रभावम् अनुभवति। इतः पूर्वं आयुष महोदय उक्तवान्, बालकः ये पश्यति सः अपि करोति। बालकः अस्माकं यस्यां परिवेशे सः निवसति, ये सः पश्यति सः अपि कर्तुम् इच्छति, विभिन्न घटकानां प्रभावम् अनुभवति। एतेषां सर्वेषां क्षेत्रेषु सम्यक् विकासस्य महत्त्वम् अस्ति, यतः बाल्यावस्थायां प्राप्त संस्कारः एव तस्य भविष्य जीवनस्य आधारः भवति। वयं सर्वे जानीमः, बालकः यदा लघुः भवति, यथा सः स्वगृहे पश्यति, यदा मातृव्यवहार, पितृव्यवहार, भ्रातृव्यवहार, भगिनीव्यवहार कथं कथं भवति, सः अपि स्वमस्तिष्के स्थापयति, एवं करोति। अतः बाल्यशिक्षायां सर्वांगीण विकासः आवश्यकम्, वयं सर्वे जानीमः। अतः बालविकासस्य शारीरिक विकासः कथं भवति? शारीरिक विकासः व्यायामेन, क्रीडया, सम्यक्तया आहारं यत् प्राप्यते तदैव बालकस्य शारीरिक विकासः भवति। एतत् तु साधारणं वाक्यम् अस्ति। यदा बालकः व्यायामं करोति, क्रीडति मित्रैः सह, तदैव तस्य शारीरिक विकासः भवति। अथ बालकस्य भाषिक विकासः कथं भवति? बाल्यावस्थायां बालकः भाषायाः ज्ञानम् इच्छति। इतः पूर्वं चर्चा कृतः। तस्य वाक्कौशलं, शब्दभण्डारः, संवादकौशलं च विकसितं भवति। काव्याध्ययनं, सम्भाषणं, पाठ्यालये संवादः च भाषिक विकासाय उत्तम उपायः। यः बाल्यावस्थायाः भवति, तस्याम् अवस्थायां सः प्री स्कूल मध्ये गच्छति। प्री स्कूल इत्युक्ते आंगनवाड़ी। आंगनवाड़ी विद्यालये अपि यदा सः गच्छति, सः तदा अपि मित्रैः सह क्रीडति। तत्र तस्य भाषा विकासः अपि भवति, शारीरिक विकासः अपि भवति, भाषिक विकासः अपि भवति। यस्याम् अवस्थायां सः अत्यधिक जिज्ञासु, यो बहूनि प्रश्नाः पृच्छन्ति, तस्य मस्तिष्के विभिन्न प्रकारेण प्रश्नः आगच्छति। यस्याम् अवस्थायां सः अनुकरणं करोति। अनुकरणम् इत्युक्ते ये सः अपि पश्यति, तस्य माता, पिता, भ्रातरः, मित्रैः सह यदा सः क्रीडति, पठति, किमपि करोति, तदैव सः कर्तुम् इच्छति। अतः बालकस्य मानसिक विकासः कथं भवति? अहं
बाल्यावस्थायां बुद्धिसम्पन्नता, चिन्तनशक्ति, स्मरणशक्ति, नवीनस्य अवधारणं च दृश्यते। बालकः प्रश्नः पृच्छति किमर्थं, कथं, किमर्थम् एवं च कथम् इति द्वौ ये शब्दाः सन्ति सा अत्यधिकं पृच्छति। यदा कुत्रापि सः पश्यति रेलयानं चलति तथा पृच्छति कथं चलति। यदा सः कोऽपि यानं पश्यति सा अपि कथयति किमर्थं यः यानं गच्छति। यदा तस्यां सार्धं तस्य माता अस्ति, पिता अस्ति, भ्रातरः अस्ति, मित्रः अस्ति, सः मित्रैः कथयति कि ये यानः कथं चलति, किमर्थम् एवं च कथं, तस्य द्वौ ये शब्दाः सन्ति सा अत्यधिकं पृच्छति। यस्य यदा पृच्छति तदैव तस्य मानसिक विकासः अतितीव्रतया भवति। बाल्यावस्थायाः सामाजिक विकासः, बाल्यावस्थायां बालकः समाजे रहनशीलता, मित्रत्वं, निर्माणं, सहयोगभावं च जानाति। सामाजिक शिक्षा, क्रीडा, समूहकार्यः, परिवारस्य सान्निध्यं सामाजिक विकासाय आवश्यकम्। सामाजिक विकासः इत्युक्ते यदा सः मित्रैः सह समूहकार्यं करोति, मित्रैः सह क्रीडयति, परिवारसह सान्निध्यं परिवारसह सान्निध्यं यदा सः निवसति तदेव कार्यं करोति, येन केन प्रकारेण सह तस्याः सामाजिक विकासः अपि भवति। अधुना संवेगात्मक विकासः। संवेगात्मक विकासः अस्य अवस्थायां बालकः स्वयं संवेगान् अनुभवति। अस्य अवस्थायां तस्य धैर्यं, दया, ये प्रकारेण तस्य भावः यदा प्रकटं भवति, यत् कदापि सः मन्दिरं प्रति गच्छति तदा तस्य प्रेमरूपेण भगवतः किमपि शिवस्य, मातरः पूजां करोति, तस्य प्रेमरूपेण पूजां करोति, तदा तस्य संवेगात्मकं, येन केन प्रकारेण तस्य संवेगात्मकं विकासः भवति। नैतिक विकासः। बाल्यावस्थायाः नैतिकमूल्याः सत्य, अहिंसा, दया, आदरः च अङ्गीकृत्य शिक्ष्यन्ते। विद्यालये परिवारस्य, अनुशासनस्य, गोष्ठ्यां च नैतिकता प्रगतिः भवति। इति तु संवेगात्मक विकासः एवं च नैतिक विकासः एवं समान रूपेण अत्र दृश्यते। अथ शिक्षायाः भूमिका। बाल्यावस्थायाः शिक्षाया भूमिका किम्? यदा इति प्रश्नः अस्माकं मध्ये आगच्छति, तस्य विद्यालयः बालकस्य सर्वांगीण विकासाय प्रेरणास्रोतः अस्ति। वयं सर्वे जानीमः, यदा बालकः विद्यालयं प्रति गच्छति तदैव तस्य सर्वांगीण विकासः भवति। सर्वांगीण मध्ये तु सर्वे विकासः आगच्छति। नूतन लेखन, संवाद कार्यशाला, संस्कृत कार्यशाला च शिक्षाया विशेषा उपायः। इति तु सर्वे शिक्षायाः मध्ये आगच्छन्ति। यदा सः विद्यालये प्रति गच्छति तदा नूतन लेखनम् अपि करोति, संवादम् अपि करोति, कार्यशालायाम् अपि गच्छति, अन्येपि बहूनि कार्याः करोति तत्र। अधुना वयं बाल्यावस्थायाः समस्याः के भवन्ति तस्यां विषये वयं चर्चाः
अत्याधुनिकता पूर्वाग्रह मूल विपर्यय आनुवंशिकतया पर्यावरणस्य दोषाः एवं बालकस्य विकासे बाधकः भवति। अतः योग्य पथ निर्देशनम् आवश्यकम्। बाल्यावस्थायाः बालकः येन प्रकारेण शिक्षकः प्राप्नुवन्ति, येन प्रकारेण सः मित्रं प्राप्नुवन्ति, तस्याः ये पथनिर्देशकः आवश्यकम् इत्यस्मिन् विषये वयं चर्चाः कुर्मः। बालकस्य विकासे बाधकः अत्याधुनिकता पूर्वाग्रह मूल्य आनुवांशिकतया पर्यावरणस्य दोषाः। पर्यावरणस्य दोषाः मध्ये तु ये जानन्ति ते वक्तुं शक्यते। अत्र ये जनाः पर्यावरणस्य दोषः, पर्यावरणं केन प्रकारेण बाल्यावस्थायाः प्रभावितं करोमि, ये जानन्ति ते हस्तम् उत्थाय वक्तुं शक्यते। अत्र हरि ओम्। जी प्रवीण महोदय। नमो नमः महोदय। यथा वयं पश्यन्ति यत् वातावरण और अथवा भौगोलिक परिस्थिति अपि कारणं भवन्ति बालकस्य शारीरिक एवं भौगोलिक संरचनायां प्रति, भौतिक संरचनायां प्रति। तो एवमेव भवितुं शक्यते। शोभनं शोभनम्। अन्येपि कोऽपि? अस्तु, चिन्ता नास्ति। दिख रहा है सभी को? अधुना बाल्यावस्थायाम् अभिभावकस्य भूमिका। बाल्यावस्थायाः अभिभावकस्य भूमिका किम् अस्ति? पालकः बालकस्य प्रथमं गुरुः भवति, वयं सर्वे जानीमः। बालकस्य पालकः तस्य माता, तस्य पिता, तस्य भ्रातारः, तस्य भगिनी, तस्य ये जनाः तस्य परिवारे भवन्ति, ते अपि तस्य प्रथमगुरुः। तस्य मार्गदर्शनम्, अनुशासनं, प्रेम, सहिष्णुता, संवाद, आदर्श प्रदर्शनम् आवश्यकम्। तस्य अनुशासनं, तस्य प्रेमं, सहिष्णुता, संवादं, परस्परं संवादं कथं भवति, केन के प्रकारेण भवति, ते अपि शिक्षयन्ति। परिवारस्य संस्कारः बालकस्य विकासे महत्वपूर्णः इति तु अत्र मुख्य पंक्तिः अस्ति। परिवारस्य संस्कारः यथा भवति तथा बालकः भवति। येन केन प्रकारेण तस्य संस्कारः बालके आगच्छन्ति इति तु अभिभावकस्य भूमिका। अतः निष्कर्षः, बाल्यावस्था मानवजीवनस्य मूलाधारः अस्ति, वयं सर्वे जानीमः। अस्य अवस्थायां शारीरिकं, भाषिकं, मानसिकं, सामाजिकं, संवेगात्मकं, नैतिकं च विकासः बालकस्य व्यक्तित्वनिर्माणे योगदानं ददाति। अस्मिन् काले प्राप्तशिक्षणं, संस्कारः च तस्य भविष्ये श्रेष्ठ नागरिकत्वे परिणमति। अतः बाल्यावस्थायाः प्रत्येक क्षेत्रे संतुलितः विकासः योग्यः
मार्गदर्शनं च अनिवार्यम्। एवमेव उत्तमः बाल्यावस्था राष्ट्रस्य अप्रतिमः भविष्यस्य निर्माणे हेतुः भवति। अस्य निष्कर्षः एवमेव भवति, बाल्यावस्थायाः तस्यः संस्कारः, शिक्षणम् अत्यधिकम् आवश्यकम् अस्ति। यदा सः उत्तम नागरिकः भवति, उत्तम नागरिकत्वे सः राष्ट्रस्य भविष्यः निर्माणे तस्य सहभागिनः कर्तुं शक्यते। एवमेव इतः पूर्वं वयं सर्वे चर्चाः कृताः बाल्यावस्थाः केन केन प्रकारेण एकः लघुबालकः तस्य शारीरिकं, भाषिकं, मानसिकं, सामाजिकं, संवेगात्मकं, नैतिकं च विकासः भवति, वयं चर्चाः कृताः स्पष्टरूपेण। समयम् अपि अभवत्। अधुना यदि कोऽपि किमपि प्रश्नम्